नमस्ते प्रिय प्रेक्षकाः। अत्र मेल्पत्तूर् नारायणभट्टवादेन विरचितात् नारायणीयात् अष्टाङ्गयोगः तल्सिद्धिप्रकारश्च इति चतुर्थदशकात् समुद्धृतः सप्तमः श्लोकः अत्र अहं पठामि। तल्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिता पुनरदः परिच्युतौ आरभेमहि च धारणादिकम्। अथ श्लोकस्य अस्य पदच्छेदः। तल् समास्वदनरूपिणीं स्थितिं तल् समाधिम् अयि विश्वनायक आश्रिताः पुनः अतः परिच्युतौ आरभेमहि च धारणादिकम्। अथ श्लोकस्य अस्य अन्वयः। अयि विश्वनायक तल्समास्वदनरूपिणीं स्थितिं त्वत्समाधिम् आश्रिताः अतः परिच्युतौ पुनः च धारणादिकम् आरभेमहि। अथ श्लोकस्य अस्य सारांशः। हे जगत्प्रभो, ब्रह्मानन्दलीनम् अवस्थाविशेषं च भवतः निर्विकल्पसमाधिं प्राप्य यदि भविष्यति तर्हि तस्याः अवस्थायाः भ्रंशं पुनः धारणादीन् प्रारभेद। धन्यवादः।